ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरतिमन्तोष्ठूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे सर्वादौ तावत् तदेव भृशादिभ्यो भुव्यच्वेरलोपश्च हलः इति सूत्रान्तर्गतत्वेन यानि उदाहरणानि भवन्ति तेषाम् उदाहरणानां विषये विशिष्टाः सिद्धान्ताः पठिताः। तत्र विगतपाठे यः सिद्धान्तः पठितः यत् उपसर्गसमानाकारं पूर्वपदं धातुसंज्ञा प्रयोजके प्रत्यये चिकीर्षिते पृथक् क्रियते इति, तस्य सिद्धान्तस्य सन्दर्भे एव तत्र उक्तं यत् एवमेव अवागल्भत् अवागल्भिष्ट इत्यादौ अपि एतस्य पृथक्करणं बोध्यम् इति। तदनन्तरञ्च इदं ज्ञापकञ्च सजातीयविषयं भवति इति विचारम् आरभ्य ततः उक्तं यत् तेन यत्रोपसर्गरूपं सकलं श्रूयते नत्वादेशेन अपहृतं तत्रैव तस्य पृथक्कृतिः इति। एवञ्च आ ऊढ ओढः ओढः इव आचर्य ओढयित्वा इति इत्यत्र त्वः ल्यप् न भवति इत्युक्तम्। ततः उक्तम् अत्र उन्मनाय्य अवगल्भ्य इति वन्न ल्यपु ज्ञापकस्य विशेषविषयत्वे षाष्ठवार्तिकं तद्भाष्यञ्च प्रमाणं भवति। तद्वार्तिकञ्च अस्माभिः पठितम्। उस्योमाङ्क्ष्वाटः प्रतिषेधः इति। उसि परतः ओमि आङि च परतः आटः प्रतिषेधः नाम तत्र पररूपादिप्रतिषेधः पररूपप्रतिषेधः वक्तव्यः वृद्धिरेव भवति इति उक्तम्। तत्र औस्रामैच्छत् औस्रीयत् औङ्कारीयत् औढीयत् इति तत्र ज्ञापकभूतं भवति। औढीयत् इत्यत्र ज्ञापकं भवति। कथं ज्ञापकं भवति सर्वं व्याख्यायाम् अस्माभिः विस्तरेण पठितम्। तत्र उक्तं यत् यदि उपसर्गस्वरूपस्य एकादेश अपहारेऽपि पृथक्करणं स्यात् तर्हि क्यचि विवक्षिते आङः पृथक्कृतौ सत्यां धातु बहिर्भावात् ऊढशब्दात् प्राक् आङः परत्र आटि सति पररूपस्य अप्रसक्तेः आङि पररूपप्रतिषेधो व्यर्थः स्यात्। उक्तज्ञापकस्य सजातीयविषयत्वे तु आङः एकादेशेन अपहारात् पृथक्करणाभावात् ओढ शब्दात् प्राक् आडागमे सति आङि पररूपप्राप्तेस्तन्निषेधः अर्थवान् भवति। अतः ज्ञापकस्य सजातीयविषयत्वे उस्योमांक्षौ इति आङ्ग्रहणम् औढीयत् इति तदुदाहरणपरभाष्यं च अत्र प्रमाणं भवति इति भावः इति तत्र उक्तम्। अपरं च कारणम् आटश्च इति च शब्देन पुनः वृद्धिविधानात् इदं सिद्धम् इत्यपि तत्र उक्तम् इति सर्वं विस्तरेण आलोड्य परिशील्य ततः परम् अस्माभिः अग्रिमं सूत्रं पठितं लोहितादिडाभ्यः क्यशु इति। अस्य च अर्थः दृष्टः। लोहितादिभ्यः डाजन्तात् भवत्यर्थे क्यश स्यात्
इति सूत्रस्य अर्थः दृष्टः। ततः क्यषन्तेभ्यः आत्मनेपदप्रत्ययाः अपि भवन्ति, परस्मैपदप्रत्ययाः अपि भवन्ति इत्येतदर्थं तत्र वाक्यशः इति सूत्रम् अग्रिमम् अस्माभिः पठितं। क्यषन्तात् आत्मनेपदं वा स्यात् इति सूत्रस्य अर्थः दृष्टः। लोहितायति लोहितायते इति रूपद्वयं तत्र दृष्टम्। ततः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् विशेषः मूलमादाय पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। आटश्चेति च शब्देनेति, आटश्चेति चकारः पुनर्वृद्धिविधानार्थः, तथा च आटोचि वृद्धिरेव यथा स्यात्, नान्यत् पररूपमिति लभ्यते इत्यपि षष्ठाध्याये ओमाङोश्च इति सूत्रे आटश्च इति सूत्रे च भाष्ये स्थितमित्यर्थः। एवञ्च एतद्वार्तिकप्रत्याख्यानपरः सौत्रश्चकारस्तद्भाष्यञ्च अत्र ज्ञापकमित्युक्तं भवति। लोहितादि भवत्यर्थे इति भृशादिभ्यो भुवि इति भुवि इति अनुवृत्तेरिति भावः। वाक्यशः परस्मैपदमिति शेषात् कर्तरि परस्मैपदम् इत्यतस्तदनुवृत्तेरिति भावः। लोहितायति इति अलोहितो लोहितो भवतीत्यर्थः इति एतावत्पर्यन्तश्च व्याख्यागतः भागः अस्माभिः पठितः। अयम् अस्मत्क्रमे 11 पाठः नामधातुप्रकरणस्य प्रावर्तिष्टा। अधुना तावत् नामधातुप्रकरणस्यास्य तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे 12 पाठः आरब्धो भवति। तत्र तदेव नाम लोहितादिराद्भ्यः क्यश् इति सूत्रे एव अन्ये विचाराः ग्रन्थकारेण ये अग्रे क्रियमाणाः सन्ति तान् विचारान् अधुना वयं कुर्मः। कथयति व्याख्याता मूलं प्रति इङ्गितं करोति। अत्रेति इति तत्र मूले यदि पङ्क्तिं पठामः तदा ज्ञायते। कथयति अत्र अच्वेः नाम भृशादिभ्यः भुव्यच्वेरलोपश्च हलः इति सूत्रं पठितं खलु। भृशादिभ्यो भुव्यच्वेरलोपश्च हलः, ततः अच्वेः इति अनुवर्तते। अतः कथयति मूले अत्र अच्वेः इत्यनुवृत्य अभूततद्भावविषयत्वं लब्धं, नाम लोहितायति लोहितायते इति यद् उदाहरणं पूर्वं साधितम् अस्माभिः परस्मैपदे आत्मनेपदे च, तत्र अलोहितः लोहितः भवति एवम् अभूततद्भावः गम्यते इति भावः। तर्हि तत्रुच्यते नाम अच्वेः इति अनुवृत्य अभूततद्भावविषयत्वं लब्धं, नाम अभूततद्भावविषयः अत्र लभ्यते इति। अतः अभूततद्भावार्थस्यापि अत्र समावेशः अस्माभिः ज्ञातव्यः। अग्रे उच्यते अभूततद्भावविषयत्वमित्यर्थः। अस्तु। असम्भवादिति अग्रे किमुक्तं मूले, तच्च लोहितशब्दस्य एव विशेषणम् इत्युक्तम्। एवं खलु। न तु डाचो सम्भवात्, नाम लोहितशब्दस्य एव विशेषणं तद्भवति। किम् अभूततद्भावार्थः यः लभ्यते तस्य सम्बन्धः प्रकृतसूत्रे तत्र लोहितशब्देन एव सह वर्तते, डाचा तु न वर्तते। डाचा सम्बन्धो नास्ति कस्य अभूततद्भावस्य इति भावः। असम्भवात् इत्युक्तं खलु। ततः कथयति अव्यक्तानुकरणात् डाचः विहितत्वेन, नाम अव्यक्तानुकरणपरः यः शब्दः भवति ततः खलु डाच् विधीयते। डाचः विहितत्वेन तस्य अभूततद्भावविषयत्वे, एवं खलु। अनुकरणत्वस्य भङ्गापत्तेः, नाम अभूततद्भावः यदि स्यात् तर्हि तु अनुकरणत्वं भङ्गं स्यात्, नाम अभूततद्भावे अनुकरणं न सम्भवति। यत् पठत् नास्ति तत् पठत् करोति इति एतादृश विवक्षा एव न भवति, एतादृशप्रसङ्गः एव न भवति। अतः एव अत्र अभूततद्भावस्य असम्भवः भवति इति अभिप्रायः।
तादृश अभूततद्भावक कल्पने प्रकृते अनुकरणत्वस्यैव भङ्गापत्तिः नाम अनुकरणत्वमेव तर्हि तत्र न तिष्ठति एवं खलु न युज्यते इति आहत्य विवक्षा एषा नाम इदं न युज्यते एषा अभूत नाम डाच् तत्र अभूततद्भावार्थे न युज्यते यतोहि तत्र अव्यक्तानुकरणात् डाच् सम्भवति तत्र च अभूततद्भाव विषयः एव न युक्तः इति भावः समीचीनम् अग्रे उच्यते एतज्जातं खलु मूले तच्च लोहितशब्दस्यैव विशेषणं न तु डाचो सम्भवः ततः नाप्यादिशब्दग्राह्याणाम् इत्युक्तं नाम तत्र लोहितादि डाज्भ्यः इति उक्तं खलु तत्र लोहितादि आदिशब्देन केषां ग्रहणम् इति चेत् तद्गणे श्यामादयः अन्येपि ये शब्दाः वर्तन्ते तेषामपि ग्रहणं स्यात् एवं खलु इति चेत् तथा न भवति अपि च यत् पूर्वं मया उक्तमासीत् खलु नाम गर्गाद्यन्तर्गणः लोहितादिगणः तथा अस्ति वा इति द्रष्टव्यं यतोहि गणपाठे भिन्नतया अपि तत्र लोहितादिगणः अस्मिन्नेव स्थले अपि दृश्यते एवं खलु तदर्थं तत्र लोहितचरितनीलफेनमद्रहरिदासमन् इति अपि तत्र पाठः दृश्यते गणपाठे किञ्च अग्रे अस्माभिः एकः श्लोकः पठिष्यते तत्रापि केचन शब्दाः पठिताः सन्ति अतः तत्रापि केचन शब्दाः श्यामादयः दृश्यन्ते सद्यः प्रकृते कौमुद्याः अनुसारं वा अथवा बालमनोरमा कर्तुः अनुसारं वा तत्र लोहितादिगणे नाम लोहितशब्दोत्तरं श्यामदुःखहर्ष इत्यादयः शब्दाः सन्ति इति भासमानं वर्तते विविधगणपाठाः अत्र द्रष्टव्याः इदमित्थन्तया गणपाठस्य निश्चयार्थम् अस्तु किमुक्तं नाप्यादिशब्दग्रहणानां ग्राह्याणां नाम सूत्रे आदिशब्दः यः पठितः वर्तते तदादिशब्दद्वारा अन्येषां च ग्रहणम् अत्र न भवति इत्युच्यते ते के श्यामादिशब्दानामिति शेषः इति व्याख्यातः कथयति कुतः कथयति तस्येति मूले उक्तं खलु तस्य प्रत्याख्यानात् नाम तस्य कस्य तच्छब्देन अत्र कः ग्राह्यः आदिशब्दः ग्राह्यः कथयति आदिग्रहणस्येत्यर्थः आदिग्रहणस्य तत्र प्रत्याख्यानात् नाम प्रत्याख्यानं कृतं वर्तते अतः इत्युच्यते अग्रे कथयति आदिग्रहणप्रत्याख्याने प्रमाणं दर्शयति तथा चेति इति आदिग्रहणस्य प्रत्याख्यानं कथं कृतमस्ति तदुच्यतां तथा चेति मूले उक्तं खलु तथा चेति वार्तिकं नाम वार्तिकमेव अस्ति भोः आदिशब्दग्रहणस्य प्रत्याख्यानपरं तत्र वार्तिकमेव भवति इति चेत् तत्र उच्यते आदिग्रहणम् अपनीय लोहितशब्दात् नाम वार्तिकमादौ पठामः लोहितडाज्भ्यः केशवचनं भृशादिषु इतराणि नाम कोऽर्थः पश्यन्तु आदिग्रहणम् अपनीय लोहितशब्दात् डाजन्तेभ्यश्च केशवचनं कर्तव्यं समीचीनम् इतराणि नाम लोहितादिगणपठितानि श्यामादीनि अत्र तु स्पष्टमेव उक्तं नाम लोहितगणे अन्येपि श्यामादयः शब्दाः केचन वर्तन्ते श्यामादीनि प्रातिपदिकानि भृशादिष्वेव पठनीयानि भृशादिषु नाम
तद् भृशादिभ्यो भुव्यच्वेरलोपश्च हलः इति सूत्रं पठितं खलु। तत्र भृशादिगणे अन्ये शब्दाः तत्र लोहितादिगणे पठिताः वर्तन्ते, पठनीयाः। केवलः अत्र क्षन्तव्य लोहितशब्द एव केवलः अत्र पठनीयः इति भावः। एवं खलु। अग्रे गच्छति। एवञ्च श्यामादिशब्देभ्यः क्यङि आत्मनेपदम् एव इति फलितम्। एवं खलु। तत्र श्यामादीनां नाम लोहितादिगणे श्यामादयः अन्ये ये शब्दाः लोहितभिन्नाः ये शब्दाः वर्तन्ते ते तत्र भृशादिगणे एव यदि पठ्येरन् तर्हि ततः आत्मनेपदप्रत्ययः एव स्यात्। इष्टश्च स एव कः आत्मनेपदप्रत्ययः एव श्यामादिभ्यः। अतः श्यामायते इत्यादयः एव तत्र प्रयोगाः भविष्यन्ति। पक्षे आत्मनेपद लोहितायति इति पद आत्मनेपद रूपाणि न भविष्यन्ति, न च तानि इष्टानि इति भावः। कथयति तस्यापीति मूले पठनीयं। कथयति न चैवं काम्य च इव क्यशोऽपि ककारः श्रूयेत। काम्यचः ककारस्य इति संज्ञा न भवति प्रयोजनाभावात् इत्युक्तं खलु पूर्वं। तर्हि तदेव क्यशोऽपि ककारः श्रूयेत। एवं खलु। क्यशः इति संज्ञा क्यशः ककारस्य इति संज्ञायाः अपि प्रयोजनं नास्ति। अतः क्यशोऽपि ककारः श्रूयेत प्रकृतसूत्रे लोहितादिराज्भिः क्यश् इति। उच्चारणसामर्थ्यादिति वाच्यं नाम उच्चारणसामर्थ्यात् तस्य ककारस्य इति संज्ञा न स्यात् इति न वक्तव्यं। कुतः? तस्यापि भाष्ये प्रत्याख्यानात् तत् कथयति। तस्यापि इति नाम आदिग्रहणस्य इव, नाम यथा आदिग्रहणस्य प्रत्याख्यानं दृश्यते तद्वत् क्यशः यः ककारः वर्तते तदेव कथयति व्याख्याता। क्यशः ककारस्यापि भाष्ये प्रत्याख्यातत्वादित्यर्थः। एवं खलु इति उच्यते। समीचीनम् इत्यस्ति। उदाह्रियते पटपटायति पटपटायते। एतावता सैद्धान्तिकः सर्वोऽपि पठितः विषयः। इदानीं क्यशः य एव अवशिष्यते इति भावः, ककारो न भवति इति एतावता पठितं। वाक्यशः इत्यनेन उभयपदित्वं तु भवत्येव सम्यक्। इदानीं पटपटायति पटपटायते इति इदानीं डाजन्तस्य उदाहरणं। लोहितशब्दात् तु क्यशः उदाहरणं लोहितायति लोहितायते इति पठितम्। इदानीं पटपटायति पटपटायते इति रूपद्वयं साधनीयं वर्तते। इदं च डाजन्तत्वं डाजन्तस्य उदाहरणं भवति। सम्यक्। कथयति अव्यक्तानुकरणात् द्व्यजवरार्थादनितौडाच्। द्यज इति जातमस्ति व्याख्याने, तत्र वकारोऽपि योजनीयः। अव्यक्तानुकरणात् द्व्यजवरार्थादनितौडाच् इति पटच्छब्दात् डाचि का स्थितिः जाता? पटत् डाच्, डाचः किम् अवशिष्यते? आ। पटत् आ। डाचि विवक्षिते सति डाचि विवक्षिते द्वे बहुलम् इति द्वित्वे पटत पटत आ नित्यमां मृडिते डाचि इति पूर्वखण्डान्तस्य तकारस्य, अर्थात् प्रथमः यत् पटत् अस्ति तस्य तकारस्य उत्तरखण्डादेः पकारस्य च पररूपे, नाम तकारपकारयोः पकारः एव भवति पररूपभूतः एकस्मिन् पकारे। अतः किं जातं? पटपटत् आ। कथयति डित्वाट् टिलोपे टेः इत्यनेन सूत्रेण पटपट् आ किमायातं? पटपटा इति शब्दः लब्धः खलु। कथयति पटपटा शब्दात् डाजन्तात् क्यशि पटपटा या, यतोहि केन केन लोहितादिराद्भ्यः क्यश्। तत्र सर्वम् आदिग्रहणादिकं सर्वं नापेक्षितमिति बुद्धौ स्थापयामः। तत्सर्वं सिद्धान्तं प्रत्याख्यानादिकं यत् कृतं तदपि बुद्धौ एकत्र स्थापयामः। सूत्रं तु तथैव वक्तव्यं यथा सूत्रकारेण उक्तम् अस्ति। तत्र प्रत्याख्यानादिकम् अस्ति तत्सर्वं पठितं यत् तदपि बुद्धौ स्थापनीयम्। अस्तु। कथयति क्यशि तदन्ता लडादीति भावः। एवं खलु। अतः लटि तिपि शपि पक्षे तत्र लटि त प्रत्ययः शपे शपि च
तत्र पटपटायति इति परस्मैपदपक्षे, पटपटायते इति च आत्मनेपदपक्षे रूपाणि भवन्ति। सम्यक्। अतः अत्र रूपाणि आदौ वदामः, ततः परम् अग्रे के सिद्धान्ताः वर्तन्ते तानपि वयं पठामः। सम्यक्। लटि परस्मैपदपक्षे पटपटायति, पटपटायतः, पटपटायन्ति, पटपटायसि, पटपटायथः, पटपटायथ, पटपटायामि, पटपटायावः, पटपटायामः। आत्मनेपदपक्षे पटपटायते, पटपटायेते, पटपटायन्ते, पटपटायसे, पटपटायेथे, पटपटायध्वे, पटपटाये, पटपटायावहे, पटपटायामहे। लिटि तत्रापि क्री लिटि परस्मैपदपक्षे आदौ वदामः। पटपटायाञ्चकार, पटपटायाञ्चक्रतुः, पटपटायाञ्चक्रुः, पटपटायाञ्चकर्थ, पटपटायाञ्चक्रथुः, पटपटायाञ्चक्र, पटपटायाञ्चकार, पटपटायाञ्चकर, पटपटायाञ्चकृव, पटपटायाञ्चकृम। भूरिटि पटपटायां बभूव, पटपटायां बभूवतुः, पटपटायां बभूवुः, पटपटायां बभूविथ, पटपटायां बभूवथुः, पटपटायां बभूव, पटपटायां बभूव, पटपटायां बभूविव, पटपटायां बभूविम। समीचीनं। ततः असिरिटि पटपटायामास, पटपटायामासतुः, पटपटायामासुः, पटपटायामासिथ, पटपटायामासथुः, पटपटायामास, पटपटायामास, पटपटायामासिव, पटपटायामासिम। समीचीनं। ततः आत्मनेपदपक्षे पटपटायाञ्चक्रे, पटपटायाञ्चक्राते, पटपटायाञ्चक्रिरे, पटपटायाञ्चकृषे, पटपटायाञ्चक्राथे, पटपटायाञ्चकृड्वे, पटपटायाञ्चक्रे, पटपटायाञ्चकृवहे, पटपटायाञ्चकृमहे। लुटि परस्मैपदपक्षे पटपटायिता, पटपटायितारौ, पटपटायितारः, पटपटायितासि, पटपटायितास्थः, पटपटायितास्थ, पटपटायितास्मि, पटपटायितास्वः, पटपटायितास्मः। आत्मनेपदपक्षे पटपटायिता, पटपटायितारौ, पटपटायितारः, पटपटायितासे, पटपटायितासाथे, पटपटायिताद्वे, पटपटायिताहे, पटपटायितास्वहे, पटपटायितास्महे। लृटि परस्मैपदपक्षे पटपटायिष्यति, पटपटायिष्यतः, पटपटायिष्यन्ति, पटपटायिष्यसि, पटपटायिष्यथः, पटपटायिष्यथ, पटपटायिष्यामि, पटपटायिष्यावः, पटपटायिष्यामः। आत्मनेपदपक्षे पटपटायिष्यते, पटपटायिष्येते, पटपटायिष्यन्ते, पटपटायिष्यसे, पटपटायिष्येथे, पटपटायिष्यध्वे, पटपटायिष्ये, पटपटायिष्यावहे, पटपटायिष्यामहे। लोटि परस्मैपदपक्षे पटपटायतु, पटपटायतात्, पटपटायतां, पटपटायन्तु, पटपटाय, पटपटायतात्, पटपटायतं, पटपटायत, पटपटायानि, पटपटायाव, पटपटायामः। आत्मनेपदपक्षे पटपटायतां, पटपटायेतां, पटपटायन्तां, पटपटायस्व, पटपटायेथां, पटपटायध्वं, पटपटायै, पटपटायावहै, पटपटायामहै। सम्यक्। ततः लङि तत्रापि परस्मैपदपक्षे अपटपटायत्, अपटपटायताम्, अपटपटायन्, अपटपटायथाः, नैव अपटपटायः, अपटपटायतम्, अपटपटायत, अपटपटायम्, अपटपटायाव, अपटपटायाम। ततः आत्मनेपदपक्षे लङि अपटपटायत, अपटपटायेताम्, अपटपटायन्त, अपटपटायथाः, अपटपटायेथाम्, अपटपटायध्वम्, अपटपटाये, अपटपटायावहि, अपटपटायामहि। विधिलिङि परस्मैपदपक्षे पटपटायेत्, पटपटायेत्, पटपटायेतां, पटपटायेयुः, पटपटायेः, पटपटायेतं, पटपटायेत, पटपटायेयं, पटपटायेव, पटपटायेम। आत्मनेपदपक्षे पटपटायेत, पटपटायेयातां, पटपटायेरन्, पटपटायेथाः, पटपटायेयाथां, पटपटायेध्वं, पटपटायेय, पटपटायेवहि, पटपटायेमहि। आशीलिङि परस्मैपदपक्षे पटपटाय्यात्, पटपटाय्यास्तां, पटपटाय्यासुः, पटपटाय्याः, पटपटाय्यास्तं, पटपटाय्यास्त, पटपटाय्यासं, पटपटाय्यास्व, पटपटाय्यास्म। आत्मनेपदपक्षे पटपटायीषीष्ट, पटपटायीषीयास्तां, पटपटायीषीरन्, पटपटायीषीष्ठाः, पटपटायीषीयास्थां, पटपटायीषीध्वं, पटपटायीषीय, पटपटायीषीवहि, पटपटायीषीमहि। ततः लुङि परस्मैपदपक्षे अपटपटायीत, अपटपटायिष्टाम्, अपटपटायिषुः, अपटपटायीः, अपटपटायिष्टम्, अपटपटायिष्ट,
अपटपटायिषम् अपटपटायिष्व अपटपटायिष्म आत्मनेपदपक्षे अपटपटायिष्ट अपटपटायिषाताम् अपटपटायिषत अपटपटायिष्ठाः अपटपटायिषाथाम् अपटपटायिढ्वम् अपटपटायिषि अपटपटायिष्वहि अपटपटायिष्महि ततः लृङि परस्मैपदपक्षे अपटपटायिष्यत् अपटपटायिष्यताम् अपटपटायिष्यन् अपटपटायिष्यः अपटपटायिष्यतम् अपटपटायिष्यत अपटपटायिष्यम् अपटपटायिष्याव अपटपटायिष्याम आत्मनेपदपक्षे अपटपटायिष्यत अपटपटायिष्येताम् अपटपटायिष्यन्त अपटपटायिष्यथाः अपटपटायिष्येथाम् अपटपटायिष्यध्वम् अपटपटायिष्ये अपटपटायिष्यावहि अपटपटायिष्यामहि इमानि रूपाणि अत्र भवन्ति समीचीनं ततः अग्रे किमुच्यते पश्यामः अभूततद्भावे इति तु नात्र सम्बध्यते इत्युक्तं कथं न सम्बध्यते इति तत्सर्वं प्रतिपादितम् अग्रे कथयति न हि अपटच्छब्दः पटच्छब्दो भवति इति युज्यते अपटच्छब्दः पटच्छब्दो भवति इति न युज्यते खलु नाम इति तादृशी विवक्षा अथवा तादृशः प्रसङ्गः तादृशः प्रयोगः एव न भवति इति भावः अग्रे कथयति ननु कृभ्वस्तियोगाभावादिह कथण्डाच् एवं खलु कुतः इदमुच्यते यतोहि अव्यक्तानुकरणाद् व्यजपरार्थः ध्वनितौडाच् इत्यत्र सूत्रार्थः दृष्टः खलु अस्माभिः किं तत्र द्व्यज अवरं न्यूनं न तु ततो न्यूनम् अनेकाजिति यावत् तादृशम् अर्थं यस्य तस्मात् डाच् स्यात् कृभ्वस्तिभिर्योगे इति सूत्रस्य अर्थः पठितः खलु तर्हि प्रकृते कृभ्वस्तीनाम् योगः स्यात् खलु एतेषां योगे सत्येव तत्र डाच् स्यात् खलु तत्र उच्यते कथं डाच् इत्यतः कृभ्वस्तियोगं विनापि मूले उक्तं खलु कृभ्वस्तियोगं विनापि इह डाच् कुतः कथयति भवत्यर्थसत्तामात्रेण इत्यर्थः तदेव मूले उक्तं खलु डाजन्तात् क्यशो विधानसामर्थ्यात् इति उच्यते तदेव व्याख्याता तदेव कथयन् अस्ति आदौ किम् उक्तवान् भवत्यर्थसत्तामात्रेण इत्यर्थः नाम प्रकृते भवत्यर्थस्य सत्ता अस्ति खलु एवं खलु यतः भुवि इत्युक्तं भ्रशादिभ्यो भुव्यच्वेरलोपश्चालः ततः भुवि इत्यनुवर्तते खलु तत्रापि अभूततद्भावः लोहितशब्दविषये एव सम्बध्यते डाचः विषये तु न सम्बध्यते परन्तु भवनार्थस्तु अस्ति एव खलु वा न वा भवनार्थस्तु पटपटायति पटपटायते इत्यादिष्वपि अस्ति एव खलु अतः तदर्थसत्तामात्रेणैव अत्र डाच् भवति कृभ्वस्तीनां योगः अपेक्षितः इति नास्ति तदर्थः अस्ति चेदपि डाच् भवति इति भावः तत्र इतोपि अस्य विशेषस्य पोषणं क्रियते पृच्छति व्याख्या कुत इत्यतः डाजन्तादिति मूले पश्यन्तु डाजन्तात् क्यशो विधानसामर्थ्यात् इति उच्यते नाम डाजन्तात् क्यश खलु विहितः अतः डाजन्तात् क्यशविधानम् एव अत्र ज्ञापकं भवति अथवा इदं विधानमेव अत्र प्रमाणं भवति यत् कृभ्वस्तीनां योगः नास्ति चेदपि कृभ्वस्तियोगं विनापि इह डाच् भवति इति भावः एवं खलु यतः यदि कृभु अस् एतेषां त्रयाणाम् अयोगे सत्यपि क्यश् न भवति स्म तर्हि विधानं कथं डाचः विधानं कथं वा शक्यते स्म एवं खलु अतः प्रकृते अर्थसत्तामात्रद्वारा अपि नाम भवनार्थसत्तामात्रद्वारा अपि अयं डाच् सम्भवति कृभ्वस्तीनां योगः साक्षात् अपेक्षित एव इति नास्ति इति प्रतिपाद्यमानं वर्तते समीचीनं ततः कथयति तद्भाष्येति मूले पश्यन्तु यत्तु इति वार्तिकं श्लोकः अस्ति खलु लोहितश्यामदुःखानि हर्षगर्वसुखानि च मूर्च्छा निद्रा कृपा धूमाः
करुणा नित्यचर्मणि इति पठित्वा श्यामादिभ्योऽपि क्यशि पदद्वयमुदाहरन्ति। श्यामायते श्यामायति श्यामायते एवं रीत्या पदद्वयमुदाहरन्ति। तद्भाष्यवार्तिकविरुद्धम् एवं खलु। कुतः कथयति भृशादिष्वितराणि इति उक्तवार्तिकभाष्यविरुद्धमित्यर्थः। तद्विरुद्धम् अस्ति भोः, तन्न युज्यते भोः इत्युच्यते। एवं खलु। इति अत्र अवगन्तव्यम्। नाम तत्र वार्तिकस्य तदेव, नाम प्रकृते लोहितादिगणे श्याम दुःख हर्ष सुख मूर्छा निद्रा कृपा धूम करुणा खलु नित्य चर्म एतादृशाः शब्दाः ये वर्तन्ते नाम अस्मिन् गणे, एतेभ्यः सर्वेभ्यः पदद्वयं यद् उदाहरन्ति तत्तु न युज्यते, तत् तेषां प्रामादिकमेव भाष्यविरुद्धञ्च भवति इति भावः। एवं खलु। व्याख्याता कथयति उक्तवार्तिकभाष्यविरोधात् तेभ्यः श्यामादिभ्यः भृशादित्वलक्षणः क्यङेव न तु क्यशित्यर्थः। ततश्च वाक्यशः इत्यस्य अप्रवृत्तेः ङित्वात् आत्मनेपदमेव इति मत्वा आह श्यामायते। श्यामो भवतीत्यर्थः। सम्यक् रूपाणि वदामः। श्यामायते श्यामायेते श्यामायन्ते श्यामायसे श्यामायेथे श्यामायध्वे श्यामाये श्यामायावहे श्यामायामहे। एवं खलु। विग्रहस्तु तथैव, नाम अश्यामः श्यामः भवति, यतोहि अभूततद्भावः भृशा, तत्र भृशादिषु अन्तर्भावश्चेदपि अभूततद्भावस्तु अस्ति एव। डाचः विषये एव अभूततद्भावः नास्ति तावदेव। लिटि क्रीं लिटि श्यामायां चक्रे श्यामायां चक्राते श्यामायां चक्रिरे श्यामायां चक्रिषे श्यामायां चक्राथे श्यामायां चक्रिड्वे श्यामायां चक्रे श्यामायां चक्रिवहे श्यामायां चक्रिमहे। लुटि श्यामायिता श्यामायिता नैव नैव भुवि लिटि अपि खलु वक्तव्यानि रूपाणि। श्यामायां बभूव श्यामायां बभूवतुः श्यामायां बभूवुः श्यामायां बभूविथ श्यामायां बभूवत्थुः श्यामायां बभूव श्यामायां बभूव श्यामायां बभूविव श्यामायां बभूविम। असिलिटि श्यामायामासा श्यामायामासतुः श्यामायामासुः श्यामायामासिथ श्यामायामासथुः श्यामायामासा श्यामायामासा श्यामायामासिव श्यामायामासिम। लुटि श्यामायिता श्यामायितारौ श्यामायितारः श्यामायितासि श्यामायितासे श्यामायितासाथे श्यामायिताध्वे श्यामायिताहे श्यामायितास्वहे श्यामायितास्महे। लृटि श्यामायिष्यते श्यामायिष्येते श्यामायिष्यन्ते श्यामायिष्यसे श्यामायिष्येथे श्यामायिष्यध्वे श्यामायिष्ये श्यामायिष्यावहे श्यामायिष्यामहे। लोटि श्यामायतां श्यामायेतां श्यामायन्तां श्यामायस्व श्यामायेथां श्यामायध्वं श्यामायै श्यामायावहै श्यामायामहि। लङि अश्यामायत अश्यामायताम् अश्यामायत अश्यामायेताम् अश्यामायन्त अश्यामायथाः अश्यामायेथाम् अश्यामायध्वम् अश्यामाये अश्यामायावहि अश्यामायामहि। विधिलिङि श्यामायेत श्यामायेयातां श्यामायेरन् श्यामायेथाः श्यामायेयाथां श्यामायेध्वं श्यामायेया श्यामायेवहि श्यामायेमहि। आशीलिङि श्यामायीषीष्ट श्यामायीषीयास्तां श्यामायीषीरन् श्यामायीषीष्ठाः श्यामायीषीयास्थां श्यामायीषीध्वं श्यामायीषीय श्यामायीषीवहि श्यामायीषीमहि। लुङि अश्यामायिष्ट अश्यामायिषाताम् अश्यामायिषत अश्यामायिष्ठाः अश्यामायिषाथाम् अश्यामायिध्वम् अश्यामायिषि अश्यामायिष्वहि अश्यामायिष्महि। लृङि अश्यामायिष्यत अश्यामायिष्येताम् अश्यामायिष्यन्त अश्यामायिष्यथाः अश्यामायिष्येथाम् अश्यामायिष्यध्वम् अश्यामायिष्ये अश्यामायिष्यावहि अश्यामायिष्यामहि। इमानि रूपाणि तत्र भवन्ति। समीचीनम्। अग्रिमः विचारः अधुना क्रियते।
तत्र कथयति व्याख्याता, ननु देवदत्तः सुखायते इति कथम्? अयं प्रयोगः कथं युज्यते? कथयति, देवदत्तस्य सुखत्वाभावात्। एवं खलु, यतः विग्रहः कथं कर्तव्यः? असुखं सुखं भवति, एवं खलु। इत्यतः आह सुखादय इति। नाम असुखं सुखं भवति इति चेत् असुखं सुखं खलु भवति। देवदत्तः सुखायति इति कथं? देवदत्तः तु अदेवदत्तः, नाम असुखी देवदत्तः सुखी देवदत्तः भवति इति अर्थः कुतः लभ्यते? केवल सुखशब्दात् इति शङ्का। तर्हि तत्र उच्यते सुखादयः वृत्तिविषये तद्वति वर्तन्ते इति। सुखादयः ये शब्दाः वर्तन्ते ते शब्दाः वृत्तिविषये, सनाद्यन्तधातुरूपा वृत्तिः एषा वर्तते पञ्चवृत्तिषु, तद्वति नाम वृत्तिविषये यदा प्रयुज्यन्ते तदा तद्वति नाम सुखं यस्मिन् वर्तते तदर्थे एते सुखादयशब्दाः भवन्ति इत्यर्थः। सम्यक् कथयति अग्रे, श्यामादिषु ये सुखदुःखादिशब्दाः गुणवचनाः ते सुखादिगुणवति वर्तन्ते इत्यर्थः। एवञ्च सुखायते इत्यस्य सुखवान् भवति इत्यर्थः। देवदत्तः सुखवान् भवति इत्यर्थः। एवं दुःखायते इत्यादावपि इत्युच्यते। समीचीनं। सुखादयो वृत्तिविषये तद्वति वर्तन्ते इत्युच्यते। सम्यक्। रूपाणि वदामः, सुखायते इति मूले दृश्यते खलु, अतः तस्य वा अपरतः रूपाणि वदामः। तद्वदेव दुःखायते इत्यस्यापि भवन्ति, अतः सुखायते इति मूले दृश्यते, अतः यद्यपि प्रयोगः न कृतः परन्तु एकस्य वदामः। सुखादयः वृत्तिविषये इत्येव उक्तम्, अतः सुखाय इति नाम धातोः रूपाणि वदामः, तावदेव। लटि सुखायते, सुखायेते, सुखायन्ते, सुखायसे, सुखायेथे, सुखायध्वे, सुखाये, सुखायावहे, सुखायामहे। लिटि सुखायां चक्रे, सुखायां चक्राते, सुखायां चक्रिरे, सुखायां चक्रिषे, सुखायां चक्राथे, सुखायां चक्रिढ्वे, सुखायां चक्रे, सुखायां चक्रिवहे, सुखायां चक्रिमहे। भुविलिटि सुखायां बभूव, सुखायां बभूवतुः, सुखायां बभूवुः, सुखायां बभूविथ, सुखायां बभूवत्थुः, सुखायां बभूव, सुखायां बभूव, सुखायां बभूविव, सुखायां बभूविम। असिलिटि सुखायामास, सुखायामासतुः, सुखायामासुः, सुखायामासिथ, सुखायामासथुः, सुखायामास, सुखायामास, सुखायामासिव, सुखायामासिम। लुटि सुखायिता, सुखायितारो, सुखायितारः, सुखायितासे, सुखायितासाथे, सुखायिताध्वे, सुखायिताहे, सुखायितास्वहे, सुखायितास्महे। लृटि सुखायिष्यते, सुखायिष्येते, सुखायिष्यन्ते, सुखायिष्यसे, सुखायिष्येथे, सुखायिष्यध्वे, सुखायिष्ये, सुखायिष्यावहे, सुखायिष्यामहे। लोटि सुखायतां, सुखायेतां, सुखायन्तां, सुखायस्व, सुखायेथां, सुखायध्वं, सुखायै, सुखायावहै, सुखायामहै। लङि असुखायता, असुखायेताम्, असुखायन्ता, असुखायथाः, असुखायेथाम्, असुखायध्वम्, असुखाये, असुखायावहि, असुखायामहि। विधिलिङि सुखायेत, सुखायेयातां, सुखायेरन्, सुखायेथाः, सुखायेयाथां, सुखायेध्वं, सुखायेय, सुखायेवहि, सुखायेमहि। आशीर्लिङि सुखायीशीष्ट, सुखायीषीयास्तां, सुखायीषीरन्, सुखायीषीष्ठाः, सुखायीषीयास्थां, सुखायीषीढ्वं, सुखायीषीय, सुखायीषीवहि, सुखायीषीमहि। लुङि असुखायिष्ट, असुखायिषाताम्, असुखायिषत, असुखायिष्ठाः, असुखायिषाथाम्, असुखायिढ्वम्, असुखायिषि, असुखायिष्वहि, असुखायिष्महि। लृङि असुखायिष्यत, असुखायिष्येताम्, असुखायिष्यन्त, असुखायिष्यथाः, असुखायिष्येथाम्, असुखायिष्यध्वम्, असुखायिष्ये, असुखायिष्यावहि, असुखायिष्यामहि। समीचीनम्। अन्येषामपि गुणवचनानाम् इत्थमेव रूपाणि तत्र ज्ञेयानि। अग्रे कथयति तत्र व्याख्याता, अग्रिमस्य विचारस्य कृते पूर्वपक्षम् उपस्थापयति। ननु लोहितशब्दात् विहितः क्यश् कथं लोहिनी शब्दात् स्यात् इत्यतः आह लिङ्गविशिष्टेति। मूले पश्यन्तु, लिङ्गविशिष्टपरिभाषया लोहिनी शब्दादपि क्यश्
एवं खलु। अतः लोहिनीयति, लोहिनीयते, अत्र तु क्षन्तव्यः पदद्वयमपि भविष्यति, परस्मैपदमपि भवति, आत्मनेपदमपि भवति। यतोहि लोहितशब्दः तु अत्र पठनीयः एव। लोहितादि डाद्भ्यः क्यश् इत्यत्र आदिशब्दः एव प्रत्याख्यातः। लोहितशब्दस्तु अस्ति एव। अतः लिङ्गविशिष्टपरिभाषया, प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इत्यनया परिभाषया तत्र लोहिनीशब्दादपि क्यश् भवति एव। अतः लोहिनीया इति नामधातुः अत्र भवति। अलोहिनी लोहिनी भवति इत्येतस्मिन् अर्थे लोहिनीयति इति परस्मैपदपक्षे, लोहिनीयते इति च आत्मनेपदपक्षे रूपं भवति। क्रमशः रूपाणि वदामः तत्र लटि परस्मैपदपक्षे। लोहिनीयति, लोहिनीयतः, लोहिनीयन्ति, लोहिनीयसि, लोहिनीयथः, लोहिनीयथ, लोहिनीयामि, लोहिनीयावः, लोहिनीयामः आत्मनेपदपक्षे। लोहिनीयते, लोहिनीयेते, लोहिनीयन्ते, लोहिनीयसे, लोहिनीयेथे, लोहिनीयध्वे, लोहिनीये, लोहिनीयावहे, लोहिनीयामहे। लिटि परस्मैपदपक्षे लोहिनीयाञ्चकार, लोहिनीयाञ्चक्रतुः, लोहिनीयाञ्चक्रुः, लोहिनीयाञ्चकर्थ, लोहिनीयाञ्चक्रतुः, लोहिनीयाञ्चक्र, लोहिनीयाञ्चकार, लोहिनीयाञ्चकर, लोहिनीयाञ्चकृप, लोहिनीयाञ्चकृम। भुविलिटि एवं लोहिनीयां बभूव, लोहिनीयां बभूवतुः, लोहिनीयां बभूवुः, लोहिनीयां बभूविथ, लोहिनीयां बभूवथुः, लोहिनीयां बभूव, लोहिनीयां बभूव, लोहिनीयां बभूविव, लोहिनीयां बभूविम। असिलिटि लोहिनीयामास, लोहिनीयामासतुः, लोहिनीयामासुः, लोहिनीयामासिथ, लोहिनीयामासथुः, लोहिनीयामास, लोहिनीयामास, लोहिनीयामासिव, लोहिनीयामासिम। समीचीनं। ततः आत्मनेपदपक्षे लोहिनीयाञ्चक्रे, लोहिनीयाञ्चक्राते, लोहिनीयाञ्चक्रिरे, लोहिनीयाञ्चकृषे, लोहिनीयाञ्चक्राथे, लोहिनीयाञ्चकृड्वे, लोहिनीयाञ्चक्रे, लोहिनीयाञ्चकृवहे, लोहिनीयाञ्चकृमहे। भुविलिटि लोहिनीयां बभूव, लोहिनीयां बभूवतुः, लोहिनीयां बभूवुः, लोहिनीयां बभूविथ, लोहिनीयां बभूवथुः, लोहिनीयां बभूव, लोहिनीयां बभूव, लोहिनीयां बभूविव, लोहिनीयां बभूविम। असिलिटि लोहिनीयामास, लोहिनीयामासतुः, लोहिनीयामासुः, लोहिनीयामासिथ, लोहिनीयामासथुः, लोहिनीयामास, लोहिनीयामास, लोहिनीयामासिव, लोहिनीयामासिम। लुटि लोहिनीयिता, लोहिनीयितारौ, लोहिनीयितारः, लोहिनीयितासि, लोहिनीयितास्थः, लोहिनीयितास्थ, लोहिनीयितास्मि, लोहिनीयितास्वः, लोहिनीयितास्म इति परस्मैपदपक्षे। आत्मनेपदपक्षे लोहिनीयितासे, लोहिनीयितासाथे, लोहिनीयिताद्भे, लोहिनीयिताहे, लोहिनीयितास्वहे, लोहिनीयितास्महे, तास्वहे, लोहिनीयितास्महे। लृटि परस्मैपदपक्षे लोहिनीयिष्यति, लोहिनीयिष्यतः, लोहिनीयिष्यन्ति, लोहिनीयिष्यसि, लोहिनीयिष्यथः, लोहिनीयिष्यथ, लोहिनीयिष्यामि, लोहिनीयिष्यावः, लोहिनीयिष्यामः आत्मनेपदपक्षे। लोहिनीयिष्यते, लोहिनीयिष्येते, लोहिनीयिष्यन्ते, लोहिनीयिष्यसे, लोहिनीयिष्येथे, लोहिनीयिष्यध्वे, लोहिनीयिष्ये, लोहिनीयिष्यावहे, लोहिनीयिष्यामहे। लोटि परस्मैपदपक्षे लोहिनीयतु, लोहिनीयतात्, लोहिनीयतां, लोहिनीयन्तु, लोहिनीय, लोहिनीयतात्, लोहिनीयतं, लोहिनीयत, लोहिनीयानि, लोहिनीयाव, लोहिनीयाम आत्मनेपदपक्षे लोहिनीयतां, लोहिनीयेतां, लोहिनीयन्तां, लोहिनीयस्व, लोहिनीयेथां, लोहिनीयध्वं, लोहिनीयै, लोहिनीयावहै, लोहिनीयामहै। लङि परस्मैपदपक्षे अलोहिनीयत्, अलोहिनीयताम्, अलोहिनीयन्, अलोहिनीयः, अलोहिनीयतम्, अलोहिनीयत,
अलोहिनीयम् अलोहिनीयाव अलोहिनीयाम आत्मनेपदपक्षे अलोहिनीयत अलोहिनीयेताम् अलोहिनीयन्त अलोहिनीयथाः अलोहिनीयेथाम् अलोहिनीयध्वम् अलोहिनीय नैव अलोहिनीये अलोहिनीयावहि अलोहिनीयामहि विधिलिङ्गे परस्मैपदपक्षे लोहिनीयेत नैव लोहिनीयेत् लोहिनीयेयात् लोहिनीयेत् लोहिनीयेतम् द्विवचने लोहिनीयेतां बहुवचने लोहिनीयेयुः मध्यमपुरुषे लोहिनीयेः लोहिनीयेतं लोहिनीयेत लोहिनीयेयं लोहिनीयेव लोहिनीयेम आत्मनेपदपक्षे लोहिनीयेत लोहिनीयेयातां लोहिनीयेरन् लोहिनीयेथाः लोहिनीयेयाथां लोहिनीयेध्वं लोहिनीयेय लोहिनीयि लोहिनीयेवहि लोहिनीयि लोहिनीये लोहिनी लोहिनीयेय लोहिनीयेवहि लोहिनीयेमहि आशीलिङ्गे परस्मैपदपक्षे लोहिनीयात् लोहिनीयास्तां लोहिनीयासुः लोहिनीयाः लोहिनीयास्तं लोहिनीयास्त लोहिनीयासं लोहिनीयास्व लोहिनीयास्म आत्मनेपदपक्षे लोहिनीयीशिष्ट लोहिनीयीषीयास्तां लोहिनीयीषीरन् लोहिनीयीशिष्ठाः लोहिनीयीषीयास्तां लोहिनीयीषीध्वं लोहिनीयीषीय लोहिनीयीषीवहि लोहिनीयीषीमहि आत्मनेपदपक्षे क्षन्तव्यः लुङि परस्मैपदपक्षे अलोहिनीयीत् अलोहिनीयिष्टाम् अलोहिनीयिषुः अलोहिनीयीः अलोहिनीयिष्टम् अलोहिनीयिष्ट अलोहिनीयिषम् अलोहिनीयिष्व अलोहिनीयिष्म आत्मनेपदपक्षे अलोहिनीयिष्ट अलोहिनीयिषाताम् अलोहिनीयिषत अलोहिनीयिष्ठाः अलोहिनीयिषाथाम् अलोहिनीयिड्वम् अलोहिनीयिषि अलोहिनीयिष्वहि अलोहिनीयिष्महि ततः लुङि परस्मैपदपक्षे अलोहिनीयिष्यत् अलोहिनीयिष्यताम् अलोहिनीयिष्यन् अलोहिनीयिष्यः अलोहिनीयिष्यतम् अलोहिनीयिष्यत अलोहिनीयिष्यम् अलोहिनीयिष्याव अलोहिनीयिष्याम आत्मनेपदपक्षे अलोहिनीयिष्यत अलोहिनीयिष्येताम् अलोहिनीयिष्यन्त अलोहिनीयिष्यथाः अलोहिनीयिष्येथाम् अलोहिनीयिष्यध्वम् अलोहिनीयिष्ये अलोहिनीयिष्यावहि अलोहिनीयिष्यामहि इमानि रूपाणि अत्र भवन्ति समीचीनम् अधुना एवम् अत्र तत्र लोहितादिडाभ्यः क्यश् इति सूत्रगतः विचारः अत्र सम्पन्नो भवति इदानीम् अग्रे अग्रिमं सूत्रम् इदानीं पठनीयं वर्तते अस्माभिः क्यङ् विधायकमेव विशिष्टे कस्मिंश्चित् अर्थे इदानीं पुनः क्यङ् उच्यमानः वर्तते सूत्रं वर्तते कष्टायक्रमणे इति सूत्रं श्रुतपूर्वम् अस्ति अस्माकं भवन्तः स्मरेयुः रामाय इति रूपसाधनवेलायां सन्निपातपरिभाषायाः अप्रवृत्तिज्ञापनार्थं कष्टायक्रमणे इति निर्देशः तत्र अस्माभिः स्वीकृतः आसीत् स च एतन्निर्देशबलात् तस्याः परिभाषायाः अनित्यत्वं सिद्धं भवति इति च अस्माभिः तत्र पठितमासीत् तत्र इदं सूत्रं मूले कष्टाय इति पदम् एतत् सूत्रे कष्टाय इति पदं तत्र ज्ञापकत्वेन स्वीक्रियते परन्तु अत्र तु भिन्नः एव विषयः भिन्नः एव प्रसङ्गः भिन्ना एव चर्चा कष्टाय इति कष्ट इति शब्दस्य चतुर्थ्यन्तं भवति चतुर्थीविभक्तेः एकवचनान्तं क्रमणे क्रमणे इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तं भवति किं कथयति व्याख्याता इति पश्यामः कथयति क्रमणशब्दं विवृणोति उत्साहे इति तत्र उच्यते सूत्रार्थं पश्यामः
वस्तुतः अत्र कर्तुः क्यङ् सर्वपश्चित्यतः क्यङ् इत्यपि अनुवर्तते। अतः सूत्रार्थं पश्यामः। चतुर्थ्यन्तात् कष्टशब्दात् उत्साहे अर्थे क्यङ् स्यात्। क्रमणशब्दस्य को अर्थः उत्साहार्थः अस्ति न। चतुर्थ्यन्तात् कष्टाय इति चतुर्थ्यन्तमस्ति खलु, अतः चतुर्थ्यन्तात् कष्टशब्दात् कष्टशब्दः अपेक्षितः उत्साहे अर्थे एवं खलु। व्याख्याता कथयति अस्वरितत्वात् क्यश् इति नानुवर्तते इति भावः। स्वरितेनाधिकारः भवति खलु, अधिकारो नाम अनुवृत्तिः अनुवर्तनम्। अतः क्यश् इति गतसूत्रे भृशा तत्र किं भृशादिभ्यः इति न, परन्तु लोहितादिडाभ्यः क्यश् तत्र क्यश् इति स्वरितः नास्ति। अस्वरितत्वात् तस्य अत्र अनुवर्तनं न भवति। सम्यक् कथयति क्रियार्थोपपदस्येति चतुर्थीति मत्वाः पापं कर्म। अस्तु अस्तु एतत् पश्चात् पश्यामः। आदौ रूपाणि वदामः। तत्र कष्टायते कष्टायेते कष्टायन्ते कष्टायसे कष्टायेथे कष्टायध्वे कष्टाये कष्टायावहे कष्टायामहे एवं खलु। पापं कर्तुम् उत्सहत् इति अर्थः वक्ष्यते, परन्तु आदौ रूपाणि वदामः। सम्यक्। तत्र लिटि रूपाणि वदामः। अत्र आत्मनेपदरूपाणि एव, यतः क्यङ् अस्ति, ङित्वं वर्तते अतः, ङिनन्तत्वं वर्तते अतः। लिटि क्रीडिटि कष्टायाञ्चक्रे कष्टायाञ्चक्राते कष्टायाञ्चक्रिरे कष्टायाञ्चक्रिषे कष्टायाञ्चक्राथे कष्टायाञ्चक्रिड्वे कष्टायाञ्चक्रे कष्टायाञ्चक्रिवहे कष्टायाञ्चक्रिमहे भुविलिटि कष्टायां बभूव कष्टायां बभूवतुः कष्टायां बभूवुः कष्टायां बभूविथ कष्टायां बभूवथुः कष्टायां बभूव कष्टायां बभूव कष्टायां बभूविव कष्टायां बभूविम असिलिटि कष्टायामासा कष्टायामासतुः कष्टायामासुः कष्टायामासिथ कष्टायामासथुः कष्टायामास कष्टायामासा कष्टायामासिव कष्टायामासिम। ततः लुटि कष्टायिता कष्टायितारौ कष्टायितारः कष्टायितासे कष्टायितासाथे कष्टायिताध्वे कष्टायिताहे कष्टायितास्वहे कष्टायितास्महे। लृटि कष्टायिष्यते कष्टायिष्येते कष्टायिष्यन्ते कष्टायिष्यसे कष्टायिष्येथे कष्टायिष्यध्वे कष्टायिष्ये कष्टायिष्यावहे कष्टायिष्यामहे। लोटि कष्टायतां कष्टायेतां कष्टायन्तां कष्टायस्व कष्टायेथां कष्टायध्वं कष्टायै कष्टायावहै कष्टायामहै। लङि अकष्टायता अकष्टायेताम् अकष्टायन्ताम् अकष्टाय पुनः वदामि अकष्टायता अकष्टायेताम् अकष्टायन्त मध्यमपुरुषे अकष्टायथाः अकष्टायेथाम् अकष्टायध्वम् अकष्टाये अकष्टायावहि अकष्टायामहि। सम्यक्। ततः विधिलिङि कष्टायेता कष्टायेयातां कष्टायेरन् कष्टायेथाः कष्टायेयाथां कष्टायेध्वं कष्टायेया कष्टायेवहि कष्टायेमहि। आशीर्लिङि कष्टायिषीष्ट कष्टायिषीयास्तां कष्टायिषीरन् कष्टायिषीष्ठाः कष्टायिषीयास्थां कष्टायिषीढ्वं कष्टायिषीय कष्टायिषीवहि कष्टायिषीमहि। ततः लुङि आशीर्लिङि उक्तानि, अधुना लुङि अकष्टायिष्ट अकष्टायिषाताम् अकष्टायिषत अकष्टायिष्ठाः अकष्टायिषाथाम् अकष्टायिढ्वम् अकष्टायिषि अकष्टायिष्वहि अकष्टायिष्महि। लृङि अकष्टायिष्यत अकष्टायिष्येताम् अकष्टायिष्यन्त अकष्टायिष्यथाः अकष्टायिष्येथाम् अकष्टायिष्यध्वम् अकष्टायिष्ये अकष्टायिष्यावहि अकष्टायिष्यामहि। इमानि रूपाणि भवन्ति। सम्यक्। व्याख्याता कथयति क्रियार्थोपपदस्येति चतुर्थी क्रियार्थोपपदस्य च कर्मणि स्थानिनः इति पूर्वं पठितमस्ति खलु। इति चतुर्थीति मत्वाः पापं कर्तुम् उत्सहते इत्यर्थः। इदञ्च सूत्रं पूर्वमस्माभिः कारकादिषु कारकप्रकरणे पठितमस्ति।
कथयति क्रमते इत्यत्र वृत्तिसर्गतायनेषु क्रमः इति तङ् अग्रे पठिष्यते। एवं खलु। अग्रे वार्तिकम् अस्ति, तद् वार्तिकमादौ पठामः। मूले सत्रकक्षकष्टकृच्छ्रगहनेभ्यः कण्वचिकीर्षायामिति वक्तव्यम्। नाम कष्टाय क्रमणे इति एतावदेव न पर्याप्तं। सूत्रम् एवं कर्तव्यं, सत्रकक्षकष्टकृच्छ्रगहनेभ्यः कण्वचिकीर्षायाम् इति सूत्रं कर्तव्यम् इति कथयति। एवं खलु। अतः तत्र एवं सूत्रं, नाम अन्येपि केचन शब्दाः सन्ति येभ्यः कण्वचिकीर्षायां तत्र अयं क्यङ् अपेक्षितः इत्युच्यते। तर्हि कण्वचिकीर्षां, कण्वस्य चिकीर्षा, कण्वचिकीर्षा, तर्हि कण्वशब्दस्य कोऽर्थः इति चेत् कथयति कण्वचिकीर्षायाम् इत्यत्र कण्वपदं व्याचष्टे कण्वं पापमिति मूले उक्तं खलु। कण्वं पापं, नाम पापशब्दस्य अर्थान्तरं भवति इति। तर्हि कोऽर्थः भवति नाम सत्र कक्ष कष्ट कृच्छ गहन एतेभ्यः शब्देभ्यः पापस्य चिकीर्षा, एवं खलु। नाम पापं कर्तुम् इच्छा इत्येतस्मिन् अर्थे क्यङ् वक्तव्यः इति भावः। कथयति सत्रादिशब्दान् विवृणोति। सत्रादय इति कथयति। सत्रादयः वृत्तिविषये पापार्थाः, वृत्तिविषये एते सत्रादयशब्दाः पापार्थाः भवन्ति, पापार्थकाः एव भवन्ति इति भावः। कथयति अग्रे तेभ्यः द्वितीयान्तेभ्यश्चिकीर्षायां क्यङ्, एवं खलु। व्याख्यातः द्वितीयान्तेभ्यः इति कथयति चिकीर्षायां द्वितीयान्तस्य एव अन्वययोग्यत्वात् इति भावः, एवं खलु। अग्रे कथयति कण्वशब्दस्तु सत्रादिशब्दानां कण्वपरत्वे तात्पर्यग्राहकः। सत्रादिशब्दाः ये वर्तन्ते तेषां कण्वपरत्वे, नाम पापपरत्वे, नाम पापार्थपरः पापार्थपरं तात्पर्यमत्र भवति, तस्य तात्पर्यस्य ग्राहकः कण्वशब्दः वर्तते। कथयति केचित्तु कण्व इति अविभक्तिकं, कण्व इति पृथक् अस्ति इति वदन्ति केचन। तर्हि कुतः कण्ववर्तिभ्यः इति व्याचक्षते, नाम कण्ववर्तयः कण्ववर्तिनः एते शब्दाः, नाम कण्वार्थे यदा एते सत्रादयः शब्दाः भवन्ति तदा एतेभ्यः क्यङ् इति केचन व्याख्यान्ति अत्र। सम्यक्। अग्रे कथयति अश्वपदविग्रहः इति मूलं पश्यन्तु। पापं चिकीर्षति इति अश्वपदविग्रहः, नाम सर्वस्यापि अत्र पापं चिकीर्षति इत्येव अर्थः, यत् कण्वशब्दस्य पापार्थः खलु। व्याख्यातः वृत्तावेव सत्रादिशब्दानां पापवाचित्वादिति भावः। इदञ्च कष्टशब्दात् अन्यत्र एव, कष्टशब्दात् अन्यत्र एव एषा व्यवस्था अवगन्तव्या। कुतः कष्टाय क्रमते इति तु स्वपदविग्रहः अस्त्येव, भाष्ये एवं विग्रहं प्रदर्श्य सत्रादिषु विग्रह अप्रदर्शनादित्याहुः, नाम एतत् सर्वमपि व्याख्यानं भाष्यानुसारी वर्तते इति भावः। एवं खलु। इति तत्र सैद्धान्तिकः विशेषः एतत् सूत्रगतः भवति। एवं खलु। अतः विशिष्टः अर्थः प्रकृते ग्राह्यः, अन्येषाञ्च शब्दानाम् अत्र समावेशः कार्यः इति। सम्यक्। अत्र उदाहरणानि भवन्ति मूले, यद्यपि सत्रायते कक्षायते इति उदाहरणद्वयमेव वर्तते, वयम् अन्यानि अपि उदाहरणानि अत्र वदन्तः एतत् सूत्रम् अग्रिमे पाठे उपसंहरिष्यामः, अग्रिमं सूत्रं च पठिष्यामः। अद्यतनपाठः तावत् अस्माभिः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन् तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते नामधातुप्रकरणस्यास्य अस्माकं क्रमे एष 12 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।